सेमाक्षभिर्यजतराः स्थिरैरङ्गैस्तुष्टुवाग्गुं सस्तनो भिव्यसे महि देवहितं यदायुः सदमेन्नु शरदो अन्दिदेव यतरानश्चकरा जरसान्दनो नाम्मा पुतरासो यत्रवितरो भवन्ति मानो मदयारिरेखयुर्गन्धोः आदिर्देवरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना आदितिर्जातमादितिर्जानितवाम्मा दीर्घायुतवाय बलाय वर्चसे सुप्रजायस्त्वाय सहस अधो जीवशरदः सदमाद्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयङ्करो सन्नः गुरुप्रजाभ्यो भयन्नः वसुभ्यः विश्वानि देव सवितरदुरितानि परासु जलभद्रान्न आसु शान्तिः शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु ओम श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीवपुरन्दराभ्यां नमः श्रीमातृपितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत् कर्मप्रधानदेवताभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विघ्नो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरि नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय हरिः तदेव लगनां सुदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे स्मरामि लाभस्तेषां जयस्तेषां कुलस्तेषां पराजयः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धर्मधरः तत्र श्रीविजयो रघोतिर्ध्रुवाणि तिरमतिरम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेममहम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्रयस्त्रीभुवनेश्वरा देवादिसन्तु नः सिद्धिं हमेशां जनार्दन विश्वे संवादं गण्डेन्द्रवाणीं च भैरवं
वन्दे काशी गुहां गंगा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानं ब्रह्म विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये रिद्धिसिद्धिसहिताय श्रीमङ्गलमूर्तये नमः।